ఓం దత్తాత్రేయ ఆయనమ శ్రీ దత్తాత్రేయ స్వామి ద్వాదశ నామ స్తోత్రం ఈ స్తోత్రాన్ని భక్తి శ్రద్ధలతోనూ అత్యంత విశ్వాసంతో పఠించటం వలన సకల దోష నివారణ రోగాల నుండి రక్షణ కలుగుతుంది మూడు సంధ్యలలో పఠించటం వలన మోక్షాన్ని పొందగలుగుతారు ఈ స్తోత్రాన్ని సహస్రం అంటే వెయ్యిసార్లు పారాయణం చేయటం వలన ఏదైనా ధర్మబద్ధమైన కోరిక ఉంటే ఆ కోరిక నెరవేరుతుందని ఫలశ్రుతి अस्य श्रीदत्तात्रेय द्वादशनामस्तोत्रमहामन्त्रस्य परमहंसऋषिः श्रीदत्तात्रेयपरमात्मा देवता अनुष्ठुप्छन्दः सकलकामनासिद्ध्यर्दे जपे विनियोगः प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे गुहान्तरेरन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठिन् नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्थी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे गुहान्तरेरन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठेन् मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्दी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टः स्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठिन् नित्यम् मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगीरोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्दी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे गुहान्तरेरन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठिन् मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखादि लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टः स्यात् सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठेन् मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्थी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलं त्रिकाले यः पठिन् नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्दी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठिन् नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्थी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठेन् नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्दी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये, व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलं त्रिकाले यः पठिन् नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा रक्षेत् यदा सत्यं न संशयः विद्यार्थी लभते विद्या रोगी रोगात् प्रमुच्यते, अपुत्रो लभते पुत्र दरिद्रो लभते धनम अभार्यो लभते भार्या सुखादी लभते सुखम मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्टस्यात्सर्वमङ्गलम् सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयहरः परः तापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठेन् नित्यम् मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखादि लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र भवेत् प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पंचमो ज्ञानविज्ञानं षष्टः स्यात् सर्वमङ्गलं सप्तमो पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रो द्वादशो करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेय हरः परः क्षयोपस्मारकुष्ठादितापज्वरनिवारणम् राजद्वारे पदे घोरे सङ्ग्रामेषु जलान्तरे गिरे रन्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभते वाञ्छितं फलम् त्रिकाले यः पठिन् मोक्षसिद्धिमवाप्नुयात् दत्तात्रेय सदा यदा सत्यं न संशयः विद्यार्थी लभते विद्यां रोगी रोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्दी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् इति श्रीदत्तात्रेयस्वामि द्वादशनामस्तोत्रम् सम्पूर्णम्